अथ मध्यमचरित्रम् मध्यमचरित्रस्य विष्णुऋषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरीशक्तिः दुर्गाबीजम् वायुस्तत्वम् यजुर्वेदस्वरूपम् श्रीमहालक्ष्मीप्रीत्यर्थम् मध्यमचरित्रजपे विनियोगः श्रीमहालक्ष्मीध्यानम् ओम् अक्षसक् परशृङ्गदेषु कुलिशम् पद्मन्धनुः कुण्डिकाम् दण्डम् शक्तिमसिञ्च चर्म घण्टाम् सुराभाजनम् शूलम् पाशसुदर्शने च दधतीम् हस्तैः प्रवाल प्रभाम् सेवेसैरिभमर्दिनीमिह महालक्ष्मीम् सरोजस्थिताम् द्वितीयोऽध्यायः महिषासुरसैन्यवधः ह्रीं ऋषिरुवाच देवासुरमभोद्युद्धम् पूर्णमब्दशतम् पुरा महिषे सुराणामधिपे देवानाम् च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा च सकलाम् देवानिन्द्रो भोन्महिषासुरः ततः पराजिता देवाः पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गरुडध्वजौ यथा वृत्तन्तयोस्तद्वन्महिषासुरचेष्टितम् तिदशाः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राज्ञनिलेन्दो नायमस्य वरुणस्य च अन्येषाम् चाधिकारान् स्वयं